येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति च नैपुण्यैर्महर्षिभिरहर्दिवं तौष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। वयम् आरम्भं कुर्मः। अस्माकं विषयः नकारस्य नत्वं कुत्र कुत्र भवति, तत्र के विशेषनियमाः सन्ति इति विषयः आरब्धः। किञ्चित् कालपर्यन्तं कृत्यप्रत्ययानां विषयः इदानीं पार्श्वे भवति। यत्र नत्वम् इति विषयः भवति तत् कृत्यप्रत्ययानाम् उदाहरणेन अत्र दर्शयति। वयं जानीमः रसाभ्यां नोणः समानपदे इति एकं सूत्रम्, अनन्तरम् अट्कुप्पाङ्गणं व्यवायेपि इति द्वितीयं सूत्रम्। एतत् सूत्रद्वयं तु प्रसिद्धं, सर्वे जानन्ति। यदा रेफ षकाराभ्यां परस्य नकारस्य षकारः भवति, एतत् सर्वत्र नियमः सः एव। अत्र नत्वं यत्र भवति रेफषकारो अपेक्षितौ एव, तत्र संशयः नास्ति। सामान्यतः यत्र कुत्रापि कदाचित् एकत्र विशेषनियमः स्यात्। अनन्तरं रेफषकारयोः अनन्तरं नकारस्य च मध्ये व्यवधानं केषाञ्चन वर्णानां व्यवधानं भवति चेदपि नकारस्य नत्वं भवति। तदपि अस्ति। अट्कुप्पाङ्गणं व्यवाये अपि इति उक्तं। व्यवधाने सति मध्ये व्यवधानं भवति चेत्, केषां वर्णानां व्यवधानं भवति चेत् अट् इत्युक्ते अट् प्रत्याहारस्य वर्णाः अ इ उ ऋ ए ओ ऐ औ ह य व र एते वर्णाः। महेश्वरसूत्रे ऐयुन् इति आरभ्य हयवरट् इति टकारपर्यन्तं ये वर्णाः भवन्ति तेषां व्यवधाने अपि, व्यवधानं नाम मध्ये अथवा निमित्त नकारयोः, रेफ नकारयोः मध्ये अथवा षकार नकारयोः मध्ये कश्चन वर्णः अट् प्रत्याहारस्य भवति तर्हि तत्र किं भवति, तत्र नकारस्य नत्वं भवति। कवर्ग कु इति उक्तं। कु इत्युक्ते कवर्गः। कवर्गस्य वर्णानां व्यवधानं भवति चेदपि नत्वं भवति। पवर्गस्य वर्णानां व्यवधानं भवति चेदपि नत्वं भवति। आङ् इति उपसर्गः भवति चेदपि नत्वं भवति। नुमागमः, नुम् सम्बन्धि नुमागमः अस्ति चेदपि भवति। परन्तु नुमागमः तत्र किमर्थम् इति वदति, अग्रे तस्मिन् विषये अहं प्रतिपादयामि। नुमागमः इत्युक्ते तत्र इजादेः सनुमः इति सूत्रे तत्र तदग्रे वदति अनुस्वार उपलक्षणार्थं। मध्ये कश्चन अनुस्वारः भवति, अर्थात् तत्र अनुनासिकवर्णः भवति, तस्य पुनः अनुस्वारः भवति इत्यादि सन्दर्भः भवति चेत् तत्रापि भवति। एवं चत्वारः नियमाः तत्र भवन्ति। अट् व्यवधाने, अट् प्रत्याहारस्य वर्णैः व्यवधाने, कवर्गस्य व्यवधाने, पवर्गस्य व्यवधाने, आङ् अनन्तरं नुम् इत्यनयोः व्यवधाने किं भवति, नकारस्य नत्वं भवति इति सामान्य। एतत् सर्वत्र अनुवर्तते, एतस्य अनुवृत्तिः सर्वत्र अस्ति, सर्वत्र एषा अनुवृत्तिः भवति। तद्विहाय विशेषनियमाः अत्र क्रियन्ते इति अहं ह्यः उक्तवान्। यदि कोऽपि ह्यः अनुपस्थितः आसीत् तर्हि तेषां कृते अहम् एतत् विवरणं कृतवान्। कृत्यचः इत्यस्य विवरणम् अस्माभिः कृतं। रेफयुक्तेन उपसर्गेण सह प्रयुज्यमानात् धातोः विहितस्य कृत्प्रत्ययस्य अच् वर्णात् परस्य नकारस्य नत्वं भवति इति उक्तं। तत्र एवमस्ति, तत्र उपसर्गे रेफः भवति, धातुः भवति, धातोः कृत्प्रत्ययः भवति,
तत्र नकारः भवति, सः नकारः अच् वर्णात् परः भवति, तर्हि तस्य नकारस्य नत्वं भवति इति वयं पठितवन्तः। तदनन्तरं वयं अग्रे किं दृष्टवन्तः, तदनन्तरं तावत्पर्यन्तं यदा अहं विवरणं कृतवान् तत्र अच् इति किमर्थम् इति, अचः परस्य इति किमर्थम् इति एकं दलप्रयोजनम् उक्तं। कदाचित् भवन्तः बहवः लघुसिद्धान्तकौमुदीं पठितवन्तः स्युः। लघुसिद्धान्तकौमुदी मध्ये सन्धिप्रकरणं वा अथवा विभक्त्यर्थप्रकरणं वा पठितवन्तः स्युः। तत्र दलप्रयोजनम् इति सम्प्रदायः नास्ति, सामान्यतः बहु अल्पं भवति। वैयाकरणसिद्धान्तकौमुद्याम् आचार्यः पाणिनीयेषु सूत्रेषु एकैकस्य शब्दस्य प्रयोजनं किमर्थं, किं प्रयोजनं किं, तत्र अचः इति शब्दस्य किं प्रयोजनम् इति कुत्रचित् विश्लेषणं करोति। तर्हि तदपि अस्माभिः दृष्ट्वा गन्तव्यमस्ति। तेन कारणेन तत्र अचः किम् इति प्रश्नः। अचः किम्, अचः किम् इत्युक्ते सूत्रे अचः इति शब्दस्य प्रयोगः किमर्थम् इति, तस्य वयं ह्यः दृष्टवन्तः। यत्र अचः परस्य न अचः परः नकारः भवति चेदेव किं भवति, अचः परस्य नकारस्यैव नत्वं भवति। यदि नकारात् पूर्वम् अच् स्वरः नास्ति तर्हि तस्य नत्वं न भवति इत्यपि वयं दृष्टवन्तः। तत्र तेन कारणेन तत्र वयम् एतद् उदाहरणमपि दृष्टवन्तः। किमासीत् तत्र प्रमग्नः इति उदाहरणं वयं दृष्टवन्तः। प्रमग्नः इति, प्रमग्नः इति तत्र वयं दृष्टवन्तः। यदा प्रमग्न, प्रमग्न, तत्र नकारात् पूर्वं गकारः, नकारात् पूर्वं स्वरः नास्ति, स्वरः नास्ति इति कृत्वा तत्र किं भवति, नकारस्य नत्वं न भवति। तर्हि प्रमग्नः इति रूपं भवति। तत्र विशेषतया द्रष्टव्यं नकारात् पूर्वं कः वर्णः इति। नकारात् पूर्वं स्वरः अस्ति भवति, नकारात् पूर्वं स्वरः नास्ति तर्हि तत्र नत्वं न भवति। तर्हि एवं नियमः। एतावत्पर्यन्तं वयं ह्यः चर्चां कृतवन्तः। इदानीं पुनः वयम् अग्रे गच्छामः। तत्र एकं वार्तिकम् अस्ति, निर्विण्णस्य उपसंख्यानम् इति वार्तिकम् अस्ति। निर्विण्णस्य उपसंख्यानम् इति वार्तिकम्। इदानीं पश्यतु, कृस्थस्य नत्वे निर्विण्णस्य उपसंख्यानं कर्तव्यम् इति पूर्णं वार्तिकम्। इदानीं तद् वार्तिकं मम स्क्रीन् मध्ये भवन्तः द्रष्टुं शक्नुवन्ति। कृस्थस्य नत्वे किमस्ति, निर्विण्णस्य उपसंख्यानं कर्तव्यम् इति। विदधातु अस्ति, विदधातु, विदधातु अहं ह्यः उक्तवान्। विदधातु अदादिप्रकरणे भवति, परस्मैपदी सकर्मकधातु, सेट् इट् सहित धातु अस्ति। तदनन्तरं तस्य किं भवति, तत्र भवन्तः जानन्ति विदधातोः वेद वित्तः वितुः इत्यपि रूपमस्ति। तस्य पुनः अपरं तु तत्र वेत्ति, विदतुः, विदन्ति इत्यपि रूपमस्ति लट्लकारे। तत्र पश्यामः निर्विण्णस्य कः विषयः इति। तत्र पश्यतु, प्रक्रिया तत्र दत्ता अस्ति। निर इति उपसर्गः, अत्र निर इति उपसर्गः विद सत्तायाम् इति विदधातु। तत्र निष्ठा इति क्तप्रत्ययः, निष्ठा इति क्तप्रत्ययः। निष्ठा इति अहं पूर्ववर्गेषु अहम् उक्तवान्। निष्ठा इत्युक्ते प्रत्ययद्वयं, क्तप्रत्ययः क्तवतु प्रत्ययः, तस्य नाम तत्र क्तवतु निष्ठा इति अस्ति। तत्र निष्ठा इति सूत्रमस्ति। निष्ठा इति सूत्रेण क्तप्रत्ययः अनन्तरं क्तवतु प्रत्ययः विधीयते। भवन्तः इदानीं स्क्रीन् मध्ये तत् सूत्रं द्रष्टुं शक्नुवन्ति। निष्ठा तत्र पश्यतु, एवं यदा भवति, यदा निर इति उपसर्गः भवति, निर इति उपसर्गः भवति, तदनन्तरं पुनः विदधातु भवति। विदधातोः अनन्तरं क्तप्रत्ययः भवति। क्तप्रत्ययः भवति चेत् तस्य क्तप्रत्ययस्य तकारः अवशिष्यते। तत्र एवं भवति, एवं नियमः अस्ति। तत्र एतद् इदानीं बहु पूर्णसूत्रस्य विवरणम् अहं न करिष्यामि, परन्तु अस्मिन् सन्दर्भे किं भवति, अत्र एकं सूत्रमस्ति,
रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति एकं सूत्रमस्ति। पश्यतु सूत्रं पाणिनेः न तु तत्र एवमस्ति अष्टमाध्यायस्य द्वितीयपादे इदं सूत्रं रदाभ्यां रेफदकाराभ्यां परस्य निष्ठातकारस्य नकारस्य अनन्तरं पूर्ववर्णस्य च किं पूर्वस्य दस्य च दहारस्य तस्य किं भवति इति तत्र किं भवति नकारादेशः भवति। दकार तकारयोः उभयोः नकारः भवति अनेन सूत्रेण। केन सूत्रेण? रदाभ्यां निष्ठातो नः पूर्वस्य च दः। अन्य प्रकरणानां यदा आवश्यकसूत्राणि अहम् अत्यन्त अनिवार्यसूत्राणि अहं विवरणं करोमि। अन्य सूत्राणि भवन्तः वर्गानन्तरं किञ्चित् दिने अभ्यासं कुर्वन्तु। किञ्चित् एकवारम् अत्र नोट् कृत्वा स्थापयन्तु। अष्टाध्यायी मध्ये गत्वा किञ्चित् पश्यतु अथवा कौमुदीं दृष्ट्वा। कारण किञ्चित् अस्माभिः स्वयं एक्सर्सैस् करणीयं भवति। पूर्णं पुरातनसूत्राणि पूर्वसूत्राणि विवरणं कृत्वा गन्तुम् अहं न शक्नोमि यदि चेत् वर्षाधिकं गच्छति अस्माकं कार्यं समापयितुं। तेन कारणेन अहं सूत्रसङ्ख्यां वदामि, भवन्तः किञ्चित् स्वयं तत् पश्यन्तु। संशयः अस्ति चेत् मह्यं मेसेज् प्रेषयतु अथवा फोन् करोतु, अहं वदामि। रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति दकारतकारयोः उभयोः नकारः भवति। तर्हि किं भवति, कथं भवति रूपं? निर अत्र दकारः आसीत् पूर्वं, तस्य नकारः जातः, न इत्यस्य स्थाने इदानीं नकारः जातः। तर्हि निर विन न इति अस्ति। निर विन न। इदानीं विषयः एवमस्ति, अत्र अन्तिमः क्तप् प्रत्ययस्य नकारः अस्ति, कृत् प्रत्ययः अस्ति। क्तप् प्रत्ययः कृत् प्रत्ययः, तत्र नकारः अस्ति। कृस्थस्य नकारस्य नत्वं भवति। परन्तु अत्र नकारात् पूर्वं कः वर्णः अस्ति? अन्तिमनकारः। अन्तिमनकारात् पूर्ववर्णः कः? नकारः। नकारः। अत्र स्वरः अस्ति वा? न। नकारात् पूर्वं स्वरः नास्ति। तेन कारणेन अत्र नत्वं भवितुं न अर्हति कृत्यचः इति सूत्रेण, कारणं स्वरः नास्ति। तर्हि अत्र विशेषनियमः क्रियते। पश्यतु, कृस्तस्य किं भवति? तत्र निर्विण्णस्य उपसंख्यानं कर्तव्यम् इति। अर्थात् निर्विण्णस्य उपसंख्यानं कर्तव्यम् इत्युक्ते निर्विण्णशब्दस्य तत्र स्वरः नास्ति चेदपि नकारस्य नत्वं भवति इति वार्तिकस्य आशयः। वार्तिकस्य अर्थः एवमस्ति। किं? वार्तिकस्य अर्थः एवमस्ति, तत्र नकारात् निर्विण्णशब्दे निर्विण्णस्य नकारस्य नत्वं विशेषतया विधीयते। वार्तिकेन विशेषविधिः अस्ति, विशेषविधिः अस्ति। अन्यथा निर्विण्ण इति भवति स्म। निर्विण्ण इति रूपं नास्ति, निर्विण्ण इति रूपमस्ति। कारणं तत्र विशेषविधिः अस्ति। वार्तिकं निर्विण्णस्य उपसंख्यानं कर्तव्यम् इति वार्तिकं। तेन वार्तिकेन तत्र नकारस्य, पश्यतु एवमस्ति, अहं ह्यः दर्शितवान्। यदा पश्यतु अत्र निर्विण्णः इति शब्दः निरविदता, निरविदता इति स्थिते तत्र किं भवति? पुनः तत्र विद इत्यस्य प्रक्रियाम् एकवारं पुनः वयं पश्यामः। निर पुनः विद इत्यस्य रदाभ्यां निष्ठादो नः इति सूत्रेण तत्र किं भवति? पश्यतु, विन इति भवति। तकारस्य स्थाने नकारादेशः भवति। पश्यतु, निर विन न इति अभवत्। पश्यतु इदानीं, पश्यतु अत्र अन्तिमनकारः, नकारात् बाकी सर्वमस्ति। यदा यदा उपसर्गः अस्ति, उपसर्गे रेफः अस्ति, तदनन्तरं धातु, तदनन्तरं क्तप्रत्ययः कृत्प्रत्ययः, नकारः अस्ति, परन्तु नकारात् पूर्वं स्वरः नास्ति। तर्हि अत्र विशेषविधिना अत्र एतस्य नकारस्य, अर्थात् तत्र किं भवति? यदि तत्र पश्यामः, निर विन इति अभवत्, तदनन्तरं पुनः तत्र एतद् भवति, किं भवति? न भवति, नकारस्य नत्वं भवति। पश्यतु, निर विन न इति भवति, निर विन न इति भवति।
नीरे वीण न इति भवति चेत् तत्र नकारः परम् अस्ति इति कृत्वा तत्र सन्धिप्रकरणे एकं सूत्रमस्ति ष्टुनाष्टुः इति सूत्रमस्ति। किं सूत्रमस्ति अत्र भवन्तः द्रष्टुं शक्नुवन्ति। एतत् सूत्रं ष्टुना ष्टुनः ष्टुः। यदा षकार टवर्गाणान्त पुनः तत्र भवन्तः सन्धिप्रकरणं द्रष्टुं शक्नुवन्ति। अहम् इदानीं सर्वसूत्राणां विवरणं न करिष्यामि, परन्तु तत्र किं भवति नकारेण सह तत्र पुनः नकारस्य योगः भवति, तत्र तस्यापि नकारस्य नकारः भवति, अत्र एतस्य नकारस्यापि नकारः भवति। तर्हि किं रूपं भवति तत्र पश्यामः। एकनिमेषः। निर पुनः वीण वीण इति भवति। वीण निर्विण्ण इति भवति रूपम्। अर्थात् एतस्यापि इदानीम् अत्रापि न भवति, तदनन्तरं पुनः पुनः अपरनकारः अस्ति निर्वीण अनन्तरं पुनः न न पश्यतु निर्वीण न इति जातं, रैट्। निर्वीण निर्वीण न मिलित्वा निर्विण्ण इति रूपं भवति। मिलित्वा निर्विण्ण भवन्तः नोट् कृत्वा स्थापयन्तु। पुनः निर्विण्ण इति शब्दः भवति। एवं रूपं भवति निर्विण्ण इति। तस्मात् पुनः सुप्रत्यये तस्मात् कः शब्दः अस्ति पुल्लिङ्गरूपमस्ति खलु निर्विण्णः इति अत्र दत्तः अस्ति। तत्र भवन्तः जानन्ति निर्विण्णः इत्यत्र निर्विण्णः इत्यत्र प्रथमा एकवचने सुप्रत्यये क्षम्यतां सुप्रत्यये पुनः यथा पूर्वं ससजुषोरुः इति ऋत्वे तदनन्तरं पुनः किं भवति अन्तिमं खरवसानयोर्विसर्जनीयः इति विसर्गे तत्र निर्विण्णः इति रूपं भवति। तद् इदानीं पूर्णम् अहं न लिखामि, भवन्तः जानन्ति। अर्थात् सुप्रत्ययः तदनन्तरं ससजुषोरुः इति ऋत्वं तदनन्तरं खरवसानयोर्विसर्जनीयः इति विसर्गः। एतत् कामन् अस्ति। यत्र यत्र पुल्लिङ्गाकारान्त पुल्लिङ्गशब्दः भवति चेत् तद् भवत्येव। तत्र सुप्रत्ययः प्रथमा एकवचने भवति, तदनन्तरं ऋत्वं भवति, तदनन्तरं विसर्गः भवति। एतद् एक स्टेप् बै स्टेप् भवन्तः सर्वदा भवतां मनसि तद् आरोप्य स्थापयतु। कारणं सर्वदा तत्र लिखित्वा दर्शनमिति कष्टं भवति, तस्य आवश्यकता अपि नास्ति, तद् भवन्तः जानन्ति। सो दिस् इस् एतद् अस्ति वस्तुतः निर्विण्णः इति रूपं भवति। निरविदत इति तत्र विशेषनियमः। अत्रत्य विशेषनियमः नाम नकारात् पूर्वं स्वरः नास्ति चेदपि अनेन नियमेन नकारस्य नत्वं भवति इत्यर्थः। इति अयं विषयः अत्र समाप्तः। निर्विण्णः इति भवन्तः नोट् कृतवन्तः स्युः। वयम् अग्रे गच्छामः। इदानीम् अस्माकम् एतत् सूत्रं समाप्तम्। इदानीं कृत्यचः इति तत्र पुनरेकवारं भवन्तः टेक्स्ट् पश्यन्तु। उपसर्गस्थात् निमित्तात् परस्य अचः उत्तरस्य कृस्थस्य कृस्थस्य इत्युक्ते कृत् प्रत्यये वर्तमानस्य इत्यर्थः। कृत् मध्ये स्थितस्य इति कृस्थस्य सूत्रे कृस्थस्य इति अस्ति। कृस्थस्य इत्यस्य कृत् प्रत्यये वर्तमानस्य इत्यर्थः। तत्र कृस्थस्य नस्य नत्वं स्यात् इत्यर्थः। प्रयाणीयम् इति उदाहरणम् उक्तं। तदनन्तरम् अचः किम् इति प्रश्नः। उत्तरं प्रमग्नः। वार्तिकं निर्विण्णस्य उपसंख्यानम् अचः परत्वाभावाद् अप्राप्ते वचनम् इति। अचः परत्वाभावाद् अप्राप्ते वचनम्। अचः परत्वाभावात् अर्थात् अत्र कृत् प्रत्ययस्य नकारस्य अचः परत्वं नास्ति। अचः परत्वं नास्ति इत्युक्ते तत्र पूर्वं स्वरवर्णः नास्ति इति कारणेन किमस्ति अप्राप्ते वचनं विशेषवाक्यम् इत्यर्थः। वार्तिकानि वचनरूपेण भवन्ति। तेन कारणेन वार्तिककारं वयं वाक्यकारः इत्यपि वदामः। तेन कारणेन यदा वयं प्रार्थनायां वाक्यकारं वररुचिम् इति वयं वदामः। वाक्यकारं वररुचिम् इति वदति भाष्यकारं। पाणिनिं भाष्यकारं वाक्यकारं वदन् वाक्यकारं तत्र वररुचिमिति एतत् किमपि अस्ति। वाक्यकारः इत्यस्य किमर्थं
इति वार्तिकानि वाक्यरूपेण भवन्ति, तत्र क्रियाविशेषणानि भवन्ति। सूत्रेषु क्रियापदं वा क्रियाविशेषणं वा न भवति। तेन कारणेन सूत्रं तदनन्तरं वाक्यमस्ति, तेन वार्तिकानि सर्वाणि वाक्यानि भवन्ति। इदानीम् एतावत् कृत्वा वयम् अग्रे गच्छामः। किञ्चित् अहं मन्दमेव गच्छामि। इदानीं तदनन्तरं किञ्चित् कालानन्तरम् एतस्य वेगवर्धनं भविष्यति। 283 अग्रिमं सूत्रं वयं पश्यामः। अग्रिमं सूत्रमस्ति किमस्ति तत्र, नेर्विभाषा इति सूत्रं। नेर्विभाषा इति सूत्रं 283 नेर्विभाषा इति सूत्रं पश्यामः। अग्रिमं सूत्रं नियमः स एव, विषयः स एव अनुवर्तते, नकारस्य न तु विषयः। अत्र विभाषा इति अस्ति, अत्र विभाषा इति अस्ति। विभाषा इति वैकल्पिक नियमः एषः। अर्थात् अत्र नकारस्य नत्वं विकल्पेन भवति, विकल्पेन भवति। अत्र कुत्रचित् रूपेषु नकारसहितरूपमपि दृश्यते, नकारसहितमपि रूपं दृश्यते। यदा उदाहरणाय प्रयापणीयम् इति रूपम् अत्र दत्तमस्ति, अग्रे भविष्यति। प्रयापनीयम् इत्यपि रूपमस्ति, प्रयापणीयम् इत्यपि रूपमस्ति। अर्थात् उभयतापि रूपं भवति, नकाररूपमपि भवति, नकाररूपमपि भवति। अर्थात् तत्र कुत्रचित् एवमस्ति, तत्र वैकल्पिकः नियमः, विकल्पेन नत्वं भवति। अत्र विकल्पेन नत्वं विधीयते। विकल्पेन नत्वं विधीयते इत्युक्ते उभयतापि भवति, इत्युक्ते नकाररूपमपि भवति, नकाररूपमपि भवति इति तस्य आशयः। तर्हि तत्र सूत्रमस्ति भवतां पुरतः, नेः विभाषा इति सूत्रमस्ति। द्विपदं सूत्रं, द्विपदं सूत्रं, पदद्वयम् अस्ति सूत्रे। नेः विभाषा इति पदद्वयम्। नेः इति पंचमी एकवचनं, विभाषा इति प्रथमा एकवचनं। तदपि द्रष्टव्यं भवति, सूत्रे यानि पदानि भवन्ति तानि पदानि कस्यां विभक्तौ भवति इति अस्माकं महत्त्वपूर्णः विषयः। तदाधारेणैव सूत्रार्थस्य अवगमनं अवगमनं भवति। पश्यतु एकवारं पुनः, नेः इति पंचमी, विभाषा इति प्रथमा एकवचनम्। अहं पूर्वमेव उक्तवान् अस्मि, सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अन्वर्तनीयं सर्वत्र। सूत्रे अर्थपूर्तिनिमित्तं ये शब्दाः न सन्ति तान् शब्दान् वयं कुतः स्वीकुर्मः? पूर्वसूत्रेभ्यः वयम् अनुवर्तनं कुर्मः। अत्रापि एते सर्वे अनुवर्तयः दृश्यन्ते। पश्यतु, अचः इति सूत्रं, किं सूत्रम् अस्ति तद् पश्यतु। अचः इति अनुवर्तते। कस्मात् सूत्रात् अनुवर्तते? कृत्यचः इति सूत्रात् अनुवर्तते। कृत्यचः इति सूत्रात् अचः इति अनुवर्तते। द्वितीयम् उपसर्गात् बहुलम् इति सूत्रात् उपसर्गात् इति अनुवर्तते। तृतीयं कृत्यचः इति सूत्रात् कृति इति अनुवर्तते। अनन्तरम् अन्तिमं रसाभ्यां नोण समानपदे इति सूत्रात् रसाभ्याम् इति अनुवर्तते। अर्थात् एते शब्दाः अत्र अनुवर्तिताः भवन्ति। एते शब्दाः अत्र आवश्यकाः सूत्रार्थविवरणाय। रसाभ्यां नोण समानपदे इति सूत्रात् रसाभ्याम् इति अनुवर्तते। तर्हि आहत्य अचः, उपसर्गात्, कृति, रसाभ्यां चतुर्णां शब्दानाम् अत्र अनुवृत्ति अस्ति। एतेष अर्थात् सूत्रस्य अर्थपूर्णतायै एते शब्दाः अपेक्षिताः। अधिकारः अस्ति अत्र। कस्मिन् अधिकारे अस्ति? पूर्वत्रा सिद्धम् इति अधिकारः, संहितायाम् इति अधिकारः। पूर्वसूत्रेपि तदेव आसीत्, कृत्यचः इत्यत्रापि एवमेव आसीत्। तेन अहम् अधिकं विवरणं न करोमि। तर्हि एतानि शब्दानि सर्वं स्वीकुर्मः, तर्हि पूर्णसूत्रं कथं भवति? रसाभ्याम्, उपसर्गात्, नेः, कृति, अचः, नः, विभाषा, नः इति भवति। पश्यतु, एते सर्वे अनुवर्तिताः।
एते सूत्रे तु नेः अनन्तरं विभाषा इत्येव पदद्वयम् अन्ये सर्वे शब्दाः अनुवर्तिताः तर्हि अनुवर्तितशब्दैः सह वयं पश्यामः चेत् पूर्णसूत्रं कथं भवति रसाभ्याम् उपसर्गात् नेः कृति अचः नः विभाषा नः इति भवति तत्र एवमस्ति केवलम् अत्र वैशिष्ट्यं नाम उपसर्गे रेफ वा तत्र शकारः वा भवतु तदावश्यकम् अर्थात् उपसर्गे रेफयुक्तेन उपसर्गेण प्रयुज्यमानात् तत्र धातु कीदृश धातु भवति निजन्त धातोः यदा कुत्रचित् धातोः निच् विधिः भवति निच् प्रत्ययस्य विधिः भवति निच् निचन्त धातु यदा निचन्त धातु इति वयं जानीमः भवन्तः यदा कदाचित् शब्दं श्रुत्वा निचन्त इति कदा पठति पाठयति शृणोति श्रावयति पश्यति दर्शयति एते सर्वे शब्दाः निचन्त शब्दाः एते सर्वे शब्दाः निचन्त शब्दाः इत्युच्यते तत्र पठति पाठयति पठति अनन्तरं पाठयति तदनन्तरं पश्यतु गच्छति गमयति पश्यति दर्शयति इति एते सर्वे शब्दाः निचन्त शब्दाः भवन्ति तत्र निच् इति प्रत्ययः भवति तस्मिन् अर्थे अर्थं तु भवन्तः जानन्ति वस्तुतः नत्व विषयः अनन्तरं निच् विषयः इति द्वौ किञ्चित् स्वतन्त्रविषयौ नत्व निचन्त इति यदि अहं शक्नोमि कदाचित् एकवारं तत्र तस्मिन् विषये ह्यः अपि उक्तवान् तस्मिन् विषये अहं विशेषवर्गं करिष्यामि तस्य कृते किञ्चित् समयः अपेक्षितः पश्यामः वयं कदाचित् तर्हि निजन्त धातोः अर्थात् यस्मिन् धातौ निच् भवति निच् प्रत्ययः विहितः यस्मात् धातोः विहितस्य कृत् प्रत्ययस्य तर्हि निजन्त धातोः विहितस्य कृत् प्रत्ययस्य किं भवति अच् वर्णात् परस्य अन्य सर्वं कृत्यचः इति सूत्रे ये नियमाः उक्ताः ते सर्वे नियमाः अत्र समानाः अर्थात् कृत् प्रत्ययस्य नकारः नकारात् पूर्वं स्वरः तर्हि नकारस्य णत्वं भवति अनन्तरम् उपसर्गे रेफः वा षकारः निमित्तं भवति परन्तु अत्र विशेषः नाम निचन्त धातोः इति एतस्य विशेषः पश्यतु अत्र निचन्त धातोः इति दृश्यते अर्थात् सूत्रार्थः कथं भवति रेफयुक्तेन उपसर्गेण रेफषकारः उभयमपि अस्ति प्रयुज्यमानात् निचन्त धातोः अनन्तरं निच् भवति निचन्त धातोः विहितस्य कृत् प्रत्ययस्य तर्हि उपसर्गः नियम पश्यामः अत्र नियमाः दत्ताः सन्ति पश्यन्तु भवन्तः यदि कश्चन धातुः रेफयुक्तेन उपसर्गेण सह प्रयुज्यते यदा उदाहरणाय प्र किमपि वा भवतु प्र अनन्तरं तत्र धातुः अस्ति या इति एक उदाहरणाय या धातुः इति अस्ति अस्माकमपि उदाहरणे या धातुः अस्ति तत्र पश्यामः वयं तदनन्तरं किम् उक्तं द्वितीयः नियमः कः अस्ति तस्मात् निच् प्रत्ययं कृत्वा आतिदेशिक धातुः निर्मितः अस्ति अर्थात् आतिदेशे निच् प्रत्ययः भवति चेत् आतिदेश धातुः इति उच्यते सः प्र अनन्तरं या अनन्तरं निच् इति प्रत्ययः तर्हि तस्मात् आतिदेशिक धातोः कश्चन कृत् प्रत्ययः भवति आगच्छति अर्थात् प्र या निच् अनन्तरं कश्चन प्रत्ययः कृत् प्रत्ययः भवति तस्मिन् कृत् प्रत्यये विद्यमानः नकारः अच् वर्णात् परः अस्ति तर्हि तस्य नकारस्य किं भवति नत्वं केन सूत्रेण नत्वं भवति कृत्यचः इति सूत्रेण तत्र नत्वं भवत्येव कृत्यचः इति प्राप्तं नत्वं वर्तमानसूत्रेण विकल्प्यते वर्तमानसूत्रेण किं भवति विकल्प्यते इत्यर्थः विकल्पेन अत्र नत्वं भवति तत्र कौमुद्याम् एकवारं सूत्रार्थं पश्यामः उदाहरणमनन्तरम् अहं दर्शयामि भवन्ते उदाहरणमपि दर्शयामि कौमुदी मध्ये कथमस्ति इति एकवारं पश्यामः
उपसर्गस्तात् निमित्तात् परस्य ण्यन्ताद् विहितः यः कृस्तस्य नस्य नः वा स्यात् विकल्पेन स्यादित्यर्थः। विकल्पेन स्यादित्यर्थः इत्युक्ते उपसर्गस्तात् निमित्तात् परस्य स्पष्टम् उपसर्गे निमित्तं भवति परस्य ण्यन्ताद् विहित धातोः अर्थात् ण्यन्त धातोः यः कृत् प्रत्ययः भवति तस्य कृत् प्रत्ययस्य नकारस्य नः वा स्यात् अचः परस्य इति उक्तमस्ति। तर्हि विकल्पेन तत्र किं भवति विकल्पेन नत्वं भवति इत्युक्ते प्रयापणीयम् इत्यपि रूपं भवति प्रयापनीयम् इत्यपि रूपं भवति। एतद् रूपम् अत्र दत्तमस्ति तेन कारणेन मया इदानीं लिखित्वा दर्शनीयम् इति नास्ति भवतः इतः अपि द्रष्टुं शक्नुवन्ति। पश्यतु पश्यतु अत्र इति प्रा इति अस्ति प्रयापणीयम् अनियर् प्रत्ययान्तः शब्दः अस्ति अत्र तत्र धातु अस्ति या धातु अस्ति तत्र या धातोः किं भवति तत्र पश्यामः वयं या प्रापणे इति धातु या धातु कस्मिन् अर्थे अस्ति या प्रापणे इति अस्ति याति याति इति भवन्तः रूपं श्रुतवन्तः याति यातः यान्ति इति या धातु अदादिगणे अस्ति परस्मैपदी सकर्मक धातु अनिट् अस्ति। एतद् एकैक धातोः अस्माभिः एतत् ज्ञातव्यं भवति तेन अस्माकम् अग्रे प्रक्रिया निमित्तं सारल्यं भवति। तर्हि या प्रापणे इति धातु अदादिगणे अस्ति अनन्तरं परस्मैपदी अस्ति तदनन्तरं सकर्मक धातु अस्ति अनिट् अस्ति। प्र इति उपसर्गः प्र इति तस्य उपसर्गः। तर्हि अत्र पश्यतु प्राधातोः या इति तत्र धातु तस्य निच् प्रत्ययः अनन्तरं तस्मात् अनीयर् प्रत्ययः वयं जानीमः किं तत्र तव्यत्तव्य अनीयर् इति वयं गतदिने पठितवन्तः। तेन सूत्रेण तव्यत्तव्य अनीयर् इति सूत्रेण तत्र किं भवति तत्र अनीयर् प्रत्ययः भवति। अनीयर् प्रत्यये तत्र किं भवति तत्र रेफस्य इत्संज्ञा लोपः भवति। तत्र एवमस्ति तत्र एक पुक् इति एक आगमः भवति। इदानीं भवन्तः अधिकचिन्ता न करणीया तस्मिन् विषये अरे इदानीं पुक् आगमः भवति इदानीं कुत्र अन्विष्य पुक् आगमम् आनयामः तत्सर्वं वयम् अग्रे पठामः परन्तु तत् प्रक्रिया दर्शनाय मया वक्तव्यम् एतत् इति कृत्वा भवन्तः जानन्तु। इदानीं महोदय यद् पुक् अस्ति श्वः आरभ्य अहम् एतत्र न भवामि भवान् प्रतिदिनं नवीनं किमपि वदति इति न वदतु। एतत् सर्वं कालान्तरे भविष्यति। इदानीम् आरम्भे तु किञ्चित् किं वदामः तद् किञ्चित् एवं चिन्तनीयं भवति एक पुक् भवतु इत्येव चिन्तयतु। इदानीम् एतस्मिन् विषये सर्वम् अहम् अनन्तरं पुक् आगमः कथं भवति इत्यादि विषये अहं प्रतिपादयामि भवन्तः चिन्ता मा कुर्वन्तु। इदानीं केवलं जानन्तु अत्र प्र या अनन्तरम् एक पुक् इति एतेन सूत्रेण भवति अर्ति ह्री ब्ली ह्री क्नु ईक्ष्मा यातां पुङ्नौ इति एकं सूत्रमस्ति। तेन सूत्रं दृष्ट्वा भीताः मा भवन्तु सर्वं वयं सरलरीत्या वयम् अग्रे पश्यामः। एतत् सूत्रमस्ति तेन सूत्रेण अत्र पुक् इति आगमः भवति। पुक् इति आगमे प इति अवशिष्यते। तर्हि प्र या निश्चित्यस्य स्थाने पुक् आगमः भवति तस्य निचः भवति। तर्हि प्र या प अनन्तरं तत्र नेरनिटि इति एकं सूत्रमस्ति तेन सूत्रेण सस्य निच् प्रत्ययस्य लोपः भवति। तर्हि प्र य प अनीय इति तावत् अस्माकम् आवश्यकं। तावत् इतः अस्माभिः अग्रे द्रष्टव्यं बस्। तर्हि भवतां हस्ते इदानीं कथमस्ति प्र य प अनीय इति अस्ति। पश्यतु इदानीं विषयः एवमस्ति। इदानीं वयं पश्यामः अर्थ या इति अस्ति तद् निचन्तमस्ति। निच् लोपः जातः चेदपि निचन्तमस्ति। तद् लोपः भवति इति कृत्वा निच् गतम् इति नास्ति। लोपः इति
तत्र लोपे अपि तत्र निच् लक्षणं तत्र अस्ति एव। तर्हि प्र या धातु तदनन्तरं प तदनन्तरम् अनीय। तर्हि इदानीम् अनीय इत्यत्र नकारः अस्ति। अनीय इत्यत्र नकारः अस्ति। तस्मात् नकारात् पूर्वं स्वरः अस्ति। प्र इति उपसर्गे रेफः अस्ति। तर्हि सर्वविधलक्षणानि अत्र सन्ति। रैट्? प्र उपसर्गे रेफः अस्ति। कृत् प्रत्ययः अनीयर्। अनीयर् प्रत्यये नकारः अस्ति। नकारात् पूर्वं स्वरः अस्ति। अनन्तरं धातु इदानीं कीदृशः अस्ति? ण्यन्त धातु अस्ति। अर्थात् धातोः अनन्तरं निच् प्रत्ययः अपि अस्ति। तर्हि सर्वविधलक्षणानि जातानि। किं किम् अस्ति एकवारं पुनः पश्यामः। उपसर्गे रेफः, उपसर्गे रेफः, तदनन्तरं द्वितीयं लक्षणं किं भवति? द्वितीयं लक्षणं कृत् प्रत्यये नकारः, नकारात् पूर्वं स्वरः। चतुर्थं लक्षणं धातु ण्यन्त धातु। तर्हि निर्विभाषा इति सूत्रस्य प्रवृत्तिः भवति। तर्हि किं भवति अत्र? अत्र यः नकारः भवति तस्य नकारस्य निर्विभाषा इति सूत्रेण किं भवति? तत्र विकल्पेन नत्वं भवति। तर्हि प्रयापणीय इति रूपं भवति। प्रयापणीय रूपद्वयं भवति। नत्वं भवति चेत् प्रयापणीय, नत्वं न भवति चेत् प्रयापनीय इति रूपद्वयं भवति। तस्मादेव अग्रेपि वयं पश्यामः कुत्रचित् उभयतापि रूपाणि पश्येयुः। कीदृशं? नत्वसहितं रूपमपि दृश्येत् पश्यति, नत्वेन रूपं पश्यति, एकस्य एव। तत्र अस्माभिः चिन्तनीयं तत्र वैकल्पिकं नत्वं, वैकल्पिकं नत्वं। तेन कारणेन प्रयापनीयम् इत्यपि रूपमस्ति, प्रयापणीयम् इत्यपि रूपमस्ति। रूपद्वयं तदेव वैकल्पिकं नत्वम् इत्युच्यते। वैकल्पिकं नत्वं भवति तत्र। तद् एवमेव अपरमेकम् उदाहरणम् अत्र आचार्यः दत्तवान्। पश्यतु। परि इति उपसर्गः, माङ्गमाने मा धातु, ततः निच्, ततः अनीयर्। तर्हि एवमेव पुकागमः भवति, निच् इत्यस्य लोपः भवति। तर्हि पश्यतु परिमापणीय, परिमापनीय इति रूपद्वयं भवति तत्र। इति रूपद्वयं भवति। अन्यदेकम् उदाहरणं सिद्धान्तकौमुद्यां तु एकमेव उदाहरणमस्ति। अत्र तु इतोपि अन्य उदाहरणानि अपि दत्तानि सन्ति। पश्यतु। इति अनीयर्। इतोपि अन्यदपि दर्शयामि अहं। पश्यतु। चानश् इति प्रत्ययः अस्ति। चानश् कृत् प्रत्ययः। पूर्वकृतन्तप्रकरणे वयं पठामः। चानश्। पश्यतु तत्र कीदृशं रूपं पश्य। चानश् प्रत्ययान्तशब्दः अस्ति। प्रयापयमान, प्रयापयमाण इति शब्दद्वयं पश्यतु। प्रयापयमान इत्यपि रूपं भवति, प्रयापयमाण इत्यपि रूपं भवति। नकारस्य विकल्पेन नत्वम्। पश्यतु प्रसिद्धं रूप शानच् इति प्रत्ययः। शानच् प्रत्ययः तु भवन्तः जानन्ति, शत्रु शानच् इति। प्राधातु या प्र उपसर्गः, या धातु निच् लट्। तत्र शानच् भवति चेत् कथं रूपं भवति? पश्यतु। प्रयाप्यमान, प्रयाप्यमाण इति शब्दः भवति। प्रयाप्यमान, प्रयाप्यमाण शानच्। कारण तत्र सर्वत्र नकारः अस्ति। अहम् एतानि उदाहरणानि किमर्थं वदामि? चानच् इत्यत्रापि नकारः अस्ति, शानच् इत्यत्रापि नकारः अस्ति। तदनन्तरं पुनः ल्युट् प्रत्ययः। ल्युट् प्रत्ययस्य अनादेशः भवति। तर्हि प्रयापन, प्रयापण, प्रयापन, प्रयापण इति रूपं। तर्हि एतत्र सर्वत्र नकारस्य नत्वं भवति इत्यर्थः। नकारस्य विकल्पेन नत्वं भवति। तर्हि निजन्तत्वं निच् यत्र भवति, धातोः यदि निच् भवति तर्हि विकल्पेन नत्वं भवति इति आशयः। इदानीं तावत् उक्त्वा सूत्रार्थं पुनरेकवारं पश्यामः। तत्र सिद्धान्तकौमुद्यां सूत्रार्थं पश्यतु भवन्तः। तस्य उदाहरणमपि मया प्रतिपादितं। सिद्धान्तकौमुद्याम् उपसर्गस्थात् निमित्तात् परस्य ण्यन्ताद् विहितः यः कृस्तस्य नस्य नो वा स्यात् इति उक्तम्। तत्र विहितः इति एकः शब्दः अस्ति।
सूत्रार्थे सूत्रार्थे कश्चन कः शब्दः विहितः इति शब्दः भवन्तः अत्र द्रष्टुं शक्नुवन्ति ण्यन्तात् विहितः इति शब्दः तस्मिन् विषये आचार्यः किञ्चित् विवरणं करोति विहितः इति शब्दः किमर्थम् अत्र विहितः इति शब्दस्य कः लाभः इति तत्र अन्यथा साक्षात् तत्र एवमपि वक्तुं शक्यते ण्यन्तात् ण्यन्ताद्यः कृस्तस्य नस्य इति वक्तुं शक्यते अर्थात् ण्यन्ताद् विहितः यः कृत् इति तत्र विशेषतया विहितविशेषणं किमर्थम् इति आचार्यस्य एकः प्रश्नः तत्र एवमस्ति कुत्रचित् सार्वधातुभ्यः यक् इति एक यक् प्रत्ययः भवति कुत्रचित् अहं दर्शयामि भवते तस्य उदाहरणं प्रयाप्यमानम् इति उदाहरणं वयं दृष्टवन्तः अत्र अहं दर्शयामि वयम् इदानीं दृष्टवन्तः पश्यतु शानच् प्रत्ययः अत्र किञ्चित् विशेषः अस्ति पश्यतु अत्र प्र इति उपसर्गः या धातु ततः निच् प्रत्ययः लट् लकारः लट् लकारार्थे शानच् प्रत्ययः भवति लट् स्थाने तत्र तत्र पश्यतु प्र या पुक्कागमः निच् लट् प्र यापि शानच् तत्र एवं नियमः अस्ति यदा तत्र सार्वधातुकः प्रत्ययः अस्ति शानच् वयं जानीमः तिंशित् सार्वधातुकम् इति अस्ति तिंशित् सार्वधातुकं प्रथमदिनेषु अहम् उक्तवान् शानच् इति प्रत्ययः सार्वधातुक प्रत्ययः तर्हि यदा सार्धधातुक प्रत्ययः भवति चेत् तत्र यक् इति एकः प्रत्ययः विशेषतया भवति सार्वधातुके यक् एते अहं पुनरपि एकवारं वदामि एतत् सर्वं श्रुत्वा भवता भयः न अनुभोक्तव्यः एतत् सर्वम् अग्रे एतानि सर्वाणि सूत्राणि पुनः विवरणं भवति विशेषतया तेन भवन्तः चिन्ता मा कुर्वन्तु सार्वधातुके यक् इति यक् प्रत्ययः भवति तर्हि तत्र एतत् सूत्रमस्ति सार्वधातुके यक् इति सार्वधातुके यक् इति एतत् सूत्रम् एतेन सूत्रेण अत्र एतत् प्र यापि य अनन्तरम् आन इति भवति शानच् इत्यस्य तस्य एक मुक् इति आगमः भवन्ति भवन्तः जानन्ति पचमानः पचमानः इत्यादि रूपेषु तत्र मान इति दृश्यते तद् वस्तुतः एक मुक् इति आगमः भवति आन इति भवति परन्तु तेन सह म इति भवति मान इति भवति वन्दमानः पचमानः इत्यादि एतस्मिन् विषये भवन्तः अधिकं ज्ञातुम् इच्छन्ति चेत् अहम् एकं लिंक अस्माकं गणे अहं पोस्ट करिष्यामि ममैव एक 12 घण्टात्मकः कश्चन वर्गः अस्ति तत्र शत्रुप्रत्ययस्य अनन्तरं शानच् प्रत्ययस्य विषये मया वर्गः कृतः अस्ति अहं तद् अस्माकं गणे अहं स्थापयामि भवन्तः समयानुसारं पश्यन्तु तर्हि कथं कुत्र आन भवति कुत्र मान भवति इत्यादि विषये अहं तत्र पीपीटी उपयुज्य दर्शितवान् अस्मि भवन्तः तद् द्रष्टुं शक्नुवन्ति समयानुसारं तत्र शत्रुप्रत्ययानाम् अपि विवरणम् अस्ति शानच् प्रत्ययस्यापि पूर्णरूपेण विवरणम् अस्ति तद् अहम् अस्माकं वाट्सप् गणे तद् लिङ्क् अहं स्थापयिष्यामि अस्तु नाम तत्र पश्यतु तत्र प्र यापि य म आन इति इतः अस्माभिः द्रष्टव्यं प्र याप य म आन इति भवति इदानीं विषयः एवमस्ति तत्र यक् इति प्रत्ययः अपि मध्ये आगतः तत्र निच् अस्ति निच्चनन्तरं तत्र कः प्रत्ययः आगतः यक् प्रत्ययः अपि आगतः तर्हि यक् प्रत्ययस्य
इदानीं पूर्वं किम् उक्तम् अस्माभिः सूत्रे निचन्त धातोः इति उक्तं राइट अस्माकं नियमः कः आसीत् उपसर्गस्तात् निमित्तात् परस्य ण्यन्तात् अर्थात् धातोः अनन्तरं निच् परन्तु इदानीं धातोः अनन्तरं निच् अनन्तरं यक् इति अपरः एकः प्रत्ययः अपि आगतः राइट इतोपि एकः प्रत्ययः मध्ये आगतः धातोः अनन्तरं पुनः निच् इति प्रत्ययः तदनन्तरं शानच् तत्र मध्ये ये आगमाः सन्ति आगमानां दोषः आगमनेन समस्या नास्ति आगमः तु यस्य विहितः तस्य भागः आगमानां स्वभावः भिन्नः आदेशानां स्वभावः भिन्नः आगमः इति शरीर अवयववत् भवति तद् विशेषतया गणनीयं नास्ति परन्तु आदेशः प्रत्ययः इत्यादिकं स्वतन्त्रं भवति तत्र इदानीं पश्यतु धातु या अनन्तरं निच् प्रत्ययः तदनन्तरं शानच् परन्तु तन्मध्ये इदानीं यक् इति एकः प्रत्ययः अपि आगतः तदेव अत्र य इति दृश्यते य इति अत्र विलन् अस्ति य इति एक विलन् रूपेण तत्र तिष्ठति कारणं किमस्ति ण्यन्तधातोः अनन्तरं कृत् प्रत्ययस्य मध्ये इदानीं किम् आगतं य इति अपरः प्रत्ययः आगतः तर्हि य इति अपरः प्रत्ययः आगतः चेत् नकारस्य विकल्पेन नत्वं भवति वा इति प्रश्नः तस्य उत्तरम् आचार्यः वदति तत्र विहितविशेषणस्य इत्यस्य आशयः कः यक् इति व्यवधाने अपि यका व्यवधाने अपि नकारस्य विकल्पेन नत्वं भवति इति बोधयितुम् आचार्यः तत्र विहितविशेषणम् इति शब्दस्य प्रयोगं कृतवान् तत्र सिद्धान्तकौमुद्यां भवन्तः पश्यन्तु विहितविशेषणं किम् विहितविशेषणम् इति किम् तर्हि तस्य उत्तरं यका व्यवधाने अपि क्षम्यताम् तत्र पश्यतु अत्र एतदपि दर्शयामि अहं विहितविशेषणम् इति किम् यका व्यवधाने यथा स्यात् इति अर्थात् यक् इति प्रत्ययेन यदि व्यवधानं भवति चेदपि तत्र किं भवति नकारस्य विकल्पेन नत्वं भवति इत्यर्थः तत्र तदर्थमेव तत्र प्रयाप्यमानं पश्य इति अस्ति प्रयाप्यमानं पश्य तत्र पश्यतु रूपद्वयम् अत्रापि भवति तत्र किमस्ति प्रयाप्यमानं तत्र प्रयाप्यमान इति शब्दः अपि भवति प्रयाप्यमान इति शब्दः अपि भवति रूपद्वयं तत्रापि भवति अर्थात् यक् प्रत्ययेन नियमः कः यक् प्रत्ययेन व्यवधानम् अस्ति चेदपि नकारस्य विकल्पेन नत्वं भवति यका व्यवधाने अपि तत्र पश्यतु सिद्धान्तकौमुदी यका व्यवधाने अपि किं भवति इति उक्तं पश्यतु एतद् वाक्यं भवन्तः स्मरन्तु यका व्यवधाने यथा स्यात् प्रयाप्यमानं पश्य इति अस्ति अर्थात् यक् इति प्रत्ययेन व्यवधानं भवति चेदपि नकारस्य नत्वं भवति इति तस्य आशयः लघुवाक्यमस्ति परन्तु विवरणं बहु अधिकं भवति इतोपि वयम् अग्रे गच्छामः इतोपि एकः विषयः अस्ति एतद् अस्ति इदानीं दुर्यानं दुर्यापनम् इति रूपद्वयमस्ति अत्र दुर्यानं दुर्यापनम् इति रूपद्वयमस्ति तत्र कश्चन विषयः चिन्तनीयः अस्ति तत्र एवमस्ति णत्वे दुर उपसर्गत्वं न पश्यामि अत्र उदाहरणमस्ति वा इति दत्तमस्ति वा इति अन्यथा अहं लिखित्वा दर्शयामि भवते तत्र एवमस्ति दर्शयामि तत्र धातु अस्ति तत्र या धातु अस्ति या धातोः किं भवति दुर इति उपसर्गः दुर इति उपसर्गः दुर उपसर्गः तदनन्तरं
या धातुः तदनन्तरं पुनः इदानीं तत्र निच् भवति अनन्तरं पुक् आगमः भवति तदनन्तरं एतत् सर्वं कृत्वा इदानीं पूर्णविवरणं न करिष्यामि एकं तु दुर्यान इति भवति एकं रूपं दुर्यान इति रूपं भवति दुर्यान अथवा एकं रूपम् एवं भवति अन्यथा दूसरं अपरं रूपमस्ति दुर्यापन राइट दुर्यापन इति अस्ति पश्यतु अत्र दुर इति उपसर्गः या धातु तत्र न इति कृत्प्रत्ययस्य नकारः अस्ति निच् अस्ति यापन इत्यत्र निच् अस्ति तर्हि तत्र किं भवितुम् अर्हति नकारस्य विकल्पेन नत्वं भवितुम् अर्हति खलु पश्यतु दुर यापन उपसर्गः दुर तत्र रेफः अस्ति या धातु ण्यन्तमस्ति तत्र पुकागमः अस्ति पकारः अस्ति चिन्ता नास्ति न अस्ति नातः पूर्वं स्वरः अस्ति पकारोत्तर अकारः तर्हि अत्र नकारस्य नकारः भवितुम् अर्हति नकारस्य नकारः भवितुम् अर्हति परन्तु अत्र नकारस्य नकारः न भवति अत्र भवन्तः रूपाणि पश्यन्तु दुर्यानम् इति रूपं भवति दुर्यापनम् इति रूपं भवति तत्र नकारस्य नत्वं न भवति किमर्थं न नत्वं भवति इत्युक्ते तत्र एकं वार्तिकम् अस्ति तद् वार्तिकम् अस्ति किं तत्र तस्य तदस्ति न तत्र एवमस्ति नत्वे दुरः उपसर्गत्वं नास्ति इति अस्ति यत्र नकारस्य नत्वविषयः भवति तत्र दुर इत्यस्य उपसर्गसंज्ञा निषेधः अस्ति तत्र एकं वार्तिकमस्ति भवन्तः नोट् कुर्वन्तु षत्वणत्वयोः उपसर्गत्वप्रतिषेधः वक्तव्यः षत्वणत्वयोः उपसर्गत्वप्रतिषेधः वक्तव्यः इति वार्तिकमस्ति तद् बहु महत्त्वपूर्णं वार्तिकमस्ति किमस्ति षत्व क्षम्यताम् षत्वणत्वयोः पूर्णं टाइप कर्तुं महान् समयः भवति भवन्तः लेखितुं शक्नुवन्ति षत्वणत्वयोः उपसर्गत्वप्रतिषेधः वक्तव्यः इति इत्युक्ते तस्य आशयः कः तस्य आशयः एवमस्ति यत्र षत्वविषयः भवति अनन्तरं यत्र नत्वविधिविषयः भवति तस्मिन् सन्दर्भे दुर इति यस्य उपसर्गत्वं नास्ति वस्तुतः उपसर्गः अस्ति परन्तु नत्वविषयः यत्र भवति चिन्तनीयं यत्र षत्वविषयः यत्र चिन्तनीयं भवति तत्र दुर इत्यस्य किं नास्ति उपसर्गत्वं नास्ति यदि तस्य उपसर्गत्वं नास्ति तर्हि उपसर्गस्तात् निमित्तात् परस्य इति विषयः तत्र न भवति उपसर्गत्वमेव नास्ति तस्य उपसर्गत्वं नास्ति चेत् किं भवति तत्र नकारस्य नत्वं न भवति कारण एषः उपसर्गः भवति चेदेव नेर्विभाषा इति सूत्रस्य प्रवृत्तिः भवति अथवा कृत्यचः इति सूत्रस्य प्रवृत्तिः भवति अनन्तरं दुर इति उपसर्गः एव नास्ति उपसर्गलक्षणं किमस्ति उपसर्गाः क्रियायोगे इति अस्ति खलु क्रियायाः यदि योगः भवति तर्हि उपसर्गसंज्ञा भवति उपसर्गसंज्ञा भवति तर्हि उपसर्गस्तात् निमित्तात् परस्य नन्दात् विहितस्य इति कार्यं भवति अत्र तु उपसर्गसंज्ञा एव नास्ति दुरे इत्यस्य उपसर्गसंज्ञा गता दुरे इत्यस्य उपसर्गसंज्ञा नास्ति कुत्र कुत्र यदा षत्वविषयः यत्र भवति यदा षत्वविधिविषयः यत्र भवति पुनः द्वितीयः विषयः नत्वविधिविषयः यत्र भवति तत्र उभयत्रापि किं भवति दुर इत्यस्य उपसर्गसंज्ञा निषेधः तस्य उपसर्गसंज्ञा नास्ति
उपसर्गसंज्ञा यदि नास्ति तर्हि तत्र नकारस्य नत्वं न भवति। तेन कारणेन किं रूपं भवति तत्र एवमेवं भवति। दुर्यानं दुर्यानम् इति रूपं भवति, अन्यथा दुर्यापनम् इति रूपं भवति। दुर्यानम् इति रूपं भवति एकम्, अन्यथा किं भवति दुर्यापनम् इति भवति। दुर्यापनम् इति रूपं भवति। दुर्यापनम् इति रूपं भवति। तत्र न इति न भवति, कुत्रापि न नास्ति। एतत् सर्वं किञ्चित् टेक्निक् अस्ति। अन्यथा कदाचित् वयं पश्यामः दुर्यानम् इति एतावत्पर्यन्तं वयं पठितवन्तः नकारस्य नत्वं भवति इति, परन्तु अत्र तु नकारस्य नत्वं न दृश्यते। तर्हि एतादृशविषयाः भवन्ति। तेन कारणेन एतत् वार्तिकम् अस्माकं मनसि स्थापनीयं। किं वार्तिकं? षत्वनत्वयोः उपसर्गत्वप्रतिषेधः वक्तव्यः इति वार्तिकम्। तेन किं भवति? तदेव आचार्यः सूत्रे अत्र वार्तिके उक्तवान्। आचार्यः वार्तिके किं वदति? नत्वे दुर उपसर्गत्वं न। नत्वे नत्वविषये, नत्वे इत्युक्ते नत्वकरणसन्दर्भे अथवा नत्वविषये किं नास्ति? दुरः दुर इत्यस्य उपसर्गत्वं न। उपसर्गत्वं न इत्युक्तं। कुत्र उक्तम्? इत्युक्तमिति कुत्र उक्तं? तदेव अहं वार्तिकम् उक्तवान्। किं वार्तिकम् उक्तवान्? तत्र एतदेव वार्तिकम् उक्तवान्। किं? षत्वनत्वयोः उपसर्गत्वप्रतिषेधः वक्तव्यः इति। तत्र पश्यतु भवन्तः, भवतां यदा बालमनोरमायाम् एतद् वार्तिकं दत्तमस्ति। भवतां पुस्तकं बालमनोरमायां तत्र अन्तिमं पश्यतु। दुरक्षत्वनत्वयोरुपसर्गत्वप्रतिषेधो वक्तव्यः इति तत्र दत्तमस्ति। पश्यतु, एतदपि नोट् कृत्वा स्थापनीयं। दुरः षत्वनत्वयोः उपसर्गत्वप्रतिषेधः वक्तव्यः इति तत्र अहम् उक्तवान् पूर्वं। दुरः षत्वनत्व एतदेव तत्र अहं लिखित्वा दर्शयामि, अत्र मुद्रितमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति इति तत्र विषयः। इत्यनेन इति भावः। तत्र तेन कारणेन इदानीं दुर्यानम् अनन्तरं दुर्यापनम् इति रूपद्वयं तत्र आचार्यः उक्तवान्। पश्यतु, दुर्यानं दुर्यापनम् इति। तेन तत्र नकारस्य नत्वं नास्ति। तस्य नियमः इदानीं मया प्रतिपादितः। तर्हि निर्विभाषा इति सूत्रस्य पूर्णं विवरणम् अत्र समाप्तम्। उपसर्गस्तात् निमित्तात् परस्य ण्यन्ताद् विहितः यः कृत् तस्य कृत् तस्तस्य तत्र वर्तमानस्य कृत् तस्तस्य इति अर्थात् तत्रत्यस्य नकारस्य नः वा स्यात् प्रयापणीयम् इति। तावदुक्त्वा वयम् इदानीम् अग्रिमं सूत्रं प्रति गच्छामः। अग्रिमसूत्रस्य किञ्चित् अनुवृत्तिपर्यन्तम् अहं वदामि, तदनन्तरं विवरणम्। इदानीम् अग्रिमं सूत्रमस्ति। किं सूत्रमस्ति? हलश्च इजुपदात् इति सूत्रमस्ति। हलश्च इजुपदात् सूत्रं 2837 विषयः नत्वनकार विषयः एव। विषयः समानः। इतोपि किञ्चित् भवता पेशेन्स् आवश्यकम्। इतोपि इजादेः सनुमः इति एकं सूत्रमस्ति। तदनन्तरं वा निंस निक्ष निन्दाम् इति एकं सूत्रमस्ति। तदनन्तरं न भा पू पू कमि इति एकं सूत्रमस्ति। चत्वारि सूत्राणि इतोपि नत्वविषयः। तदनन्तरं पुनः वयं प्रत्यागच्छामः कुत्र? अस्माकं कृत्यप्रत्ययविषये। तर्हि इदानीम् अस्माकं पुरतः सूत्रं दृश्यते। हलश्च इजुपथात् इति सूत्रं। नत्वविषयः अनुवर्तते। नत्वैव विषयः। हलः च इच् उपधात् इति तत्र पदच्छेदः। हलः इति पंचमी एकवचनं, च इति अव्ययम्, इच् उपधात् इति पंचमी एकवचनम्। इच् इति प्रत्याहारः। इच् इति प्रत्याहारः। इच् प्रत्याहारः भवति। इच् प्रत्याहारः नाम किमस्ति? तत्र इ उ ऋ लृ ए ओ ऐ औ एते वर्णाः तत्र इच् इति।
ऐ उण् इति सूत्रे ईकारादारभ्य ऐ औच् सूत्रे औकारपर्यन्तं वर्णाः के वर्णाः भवन्ति इ उ ऋ लृ ए ओ ऐ औ एते वर्णाः उपधायाम् इति उपधा मध्ये एते वर्णाः भवन्ति चेत् हलः च इच् उपधात् इति त्रिपदं सूत्रम् अनुवृत्ति अचः इति अनुवर्तते कृत्यचः इति सूत्रात् कृत्यचः कृति इत्यपि ततः एव अनुवर्तते नेः इति पूर्वसूत्रात् नेर्विभाषा इति सूत्रात् नेः इति अनुवर्तते नेर्विभाषा इति पूर्णं सूत्रम् अनुवर्तते नेर्विभाषा कृत्यचः इति सूत्रद्वयमपि कृत्यचः इत्यपि अनुवर्तते तत्र नेर्विभाषा इत्यपि अनुवर्तते तदनन्तरं रसाभ्यां नोणसमानपदे इति सूत्रात् एतदपि अनुवर्तते पूर्वत्र सिद्धम् इत्यधिकारः संहितायाम् इत्यधिकारः एतावदुक्त्वा वयम् अत्र तिष्ठामः एतस्य सूत्रस्य विवरणं नकारस्य नत्वोदि विषयः अनुवर्तते श्वः प्रातःकाले पुनः वयम् एतस्य अग्रिम विषय चिन्तयामः धन्यवादः महोदय धन्यवादः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः